पूर्णपीठमहमात्मकं श्रिता शुद्धभानुतनुरद्वयप्रधा शुद्धभानुतनुरद्वयप्रधा नन्दसाररसवाहिनी सताम्। नन्दसाररसवाहिनी सताम्। अस्य पदसंगतिः एवं भवति। सतां कृते हे शिवे त्वं सतां कृते शुद्धभानुतनु शुद्ध चित् सूर्यात्मिका सती अद्वय प्रधा आनंद रस वाहिनी अद्वय प्रधा रूप आनंदस्य रसम वाहयति आनंद रस वाहिनी और किं भूयः त्वं मलत्रय विलापिनी मलत्रय कामपूर्ण जगाराख्य एतेषु आणव माणीय कार्मणमलम स्वस्मिन् प्रविलापयति मलानां शोधनम् अपाकरणम् एव मलानां प्रविलापः पूर्णपीठम महमात्मकं शिवे पूर्णपीठम अहमात्मकम् आश्रयति तत्र श्रिताः कथं श्रिता आदौ मलत्रयं प्रविलाप्य पूर्णगिरिपीठे आणवं जगार जालंधरपीठे माय्येयं कामगिरिपीठे आणवं पूर्णगिरिपीठे माय्येयं येषां क्रमः तापूजावो इत्यत्र ओजापूका इति क्रमः भवति। ओड्याणपीठः जालंधरपीठः पूर्णगिरिपीठः तस्य उपरि भवति। ये तत्र कापूजावो इति सृष्टिक्रमे भवति। काम पूर्ण जालंधरपीठः ओड्याणपीठः अस्मिन् भवति पूजा पूका पूजा काऊ पूर्णगिरिपीठे ओकारपीठे ओड्याणपीठे तत्र मूलाधारे यतो हि कालीक्रमे मूलाधारे भवति विश्रान्तिचक्रम् अतएव व्युत्क्रमः भवति पूजा को का जाओ तो एवं मलत्रय पूर्णपीठेषु मलत्रयं प्रविलाप्य पूर्णगिरिपे पूर्णाहन्ताया स्वारः भवति। पूर्णगिरिपीठे अहमात्मकं भूत्वा तत्तम् आश्रयति तत्र स्थिताः और तत्र किं शुद्ध चिन्मात्र भूमा चिन्मात्र रूपेण चित् सूर्य रूपेण आनंद रसम प्रवाहयति सताम अर्थात ये सन्मार्गम अनुसरत। हे शिवे स्वाभाविक शब्दराशि स्वरूपात्मना प्रकाश विश्राम भूमे मलत्रयस्य आणवमायीय कार्म रूपस्य प्रविलापिनी विलयकारिणी अहमात्मकं प्रकाशस्य आत्मविश्रांतिरेव अहमस्मि। तत्र आत्मनः संकोच हेतुभूतं भवति माय्येयं मलं तदनन्तरं द्वैत प्रथात्मकं भवति काणवं द्वैत प्रथारूपं भवति माय्येयं शुद्धाशुद्धवासनामयत्वं भवति कर्मणम् एतान् प्रविलाप्य अतीत्य ओड्याणपीठे शुद्धाहंकार रूपेण भगवती विराजमाना तत्र अनुत्तराद अकारादारभ्य शक्ति प्रसार रूप हकाराक्षर पर्यन्तं प्रत्याहार न्यायः प्रत्याहारः भवति। प्रत्याहार सूत्रं किं भवति भवति भट्टजी आदिरन्त्येन सहेता आदिरन्त्येन सहित अस्य वृत्तिः किम् अन्त्ये नेता सहित आदिर्मध्यगानं यस्य स्वस्य संज्ञा स्यात् यथानिति अ यु रि एषां वर्णानां प्रत्येकम् अष्टादश भेदः इतः एवमेव अस्य नाम भवति प्रत्याहारक्रम। प्रत्याहारक्रमेण प्रत्याहारन्यायेन अकारम् आरभ्य हकारपर्यन्तानां सर्वेषाम् एव मात्रकाक्षराणाम् अस्मिन् समावेशः जायते। सर्वेषां स्वात्मानन्दपूर्णात् अनुत्तरात् अकारात् एकः अकारः भवति अनुत्तरः। आगमशास्त्रे अकारः अवर्णः अनुत्तर इति पदेन निर्दिश्यते। तो तस्मादकारादारभ्य
शक्ति प्रसार रूप हगाराक्षर पर्यन्तम शक्ति प्रसार शक्ति प्रसार शक्ति प्रसृततमावस्था भवति हकार अतएव अकार हकारयोरन्तर्वर्ती संपूर्णं विश्व प्रपंचम समाविष्टम् अतएव अहमी अहंकार अकार हकारयोः समाहारेण अनुस्वार बिंदु बिंदुगो गौरैक्य बोधतयान्ति अकार अकार इत्यनयोः समाहारान्ते बिंदोः ऐक्यबोधः तत्र अनुस्वार बिंदोर् बोधकतया पुनः अकार एव लीयते अकारः अकारः पुनः अकारः अकार अकार उत्तरवर्ती यद्वा बिंदु अनुस्वार अकार हकार उत्तरवर्ती पुनः अकारः भवति अतएव स्वातन्त्र्यं कर्तृत्वं मुख्यमैश्वर्यम् इति अकारस्य एव तावत् मन्यते अकारः सर्ववर्णाभ्यः ये इति लिखितं प्रकाशात्मक प्रथा प्रथा इत्यत्र लिखितम् आगमशास्त्रे ओ हकारः अकारः शिवः स तनुः शरीरं यस्याः तथा भूताः अद्वयो वखण्डः प्रकाशानन्दनः आनन्दः तयोः साररसं वहति तस्य प्रकाशानन्दयोः साररसं वहति तत्शीला ये तात्शील्ये प्रकरणे पूर्ण पीठं श्रितः नाम आश्रयितुं शीलम् अस्याः इति यद्वा तयोः आनंद रसवाहिनी आनंद रसं प्रवाहयितुं शीलम् अस्याः इति तात्शील्ये अर्थे रसवाहिनी इति पदस्य प्रयोगः वर्तते तयोः साररसं वहति तत्शीला त्वं सतां सज्जनानां क्रमदर्शन अनुशीलन सर्वस्वानां शरणम् असि शिवस्य भास्कर रूपत्वं तदभिन्न विमर्शस्य रूप मरीचि रूप तत्र भास्कर रूपत्वं नाम ये तत्र चित् सूर्यात्मकत्वम् इत्येव अर्थः समीचीनं प्रति यतो हि शुद्ध भानु तरुण द्वय प्रधा शुद्ध भानु शुद्ध भानुरेव शुद्ध चिन्मात्र रूप चित् सूर्यस्य अद्वय प्रथात्मकं तत्र भानुः यथा सूर्यस्य प्रकाशात्मकत्वं भवति स्थूल सूर्यस्य तद्वत् चित् सूर्यस्य न भवति चित् सूर्यस्य केवलं विशुद्ध संविधमात्रात्मकत्वात् तत्र भानु शिवस्य भास्कर रूपत्वं तदभिन्न विमर्शस्य मरीचि रूपत्वं शिवः भास्कर रूपः शिवस्य मरीचयः शिवस्य अभिन्नाः मरीचयः रश्मिस्थानीयाः तेन प्रमेय जगतो अवभासनम् यद्विलासत्वे विलासस्तवे अमृतानंद योगिना लिखितम् सप्रकाश शिव एव भास्करः यत् साधारणाः बाह्य आकाशस्थिताय सूर्याय अर्घ्यादिकं प्रयच्छन्ति और तेभ्यः तत्र यो यजन कर्मठः तस्य पाश छिदुरस्य भैरवः इति हृदय पद्म कर्णिकायां यः षट्त्रिंशत् तत्त्वात्मकं वेद्यं तत्र देव्याः पीठत्वेन यत् कल्प्यते ब्रह्माण्ड जातं तस्य वर्णनम् उपरितने श्लोके आगतः इदानीं तस्मिन् पीठे यथा साधारणाः लौकिकाः पूजादौ सूर्याय अर्घ्यं प्रयच्छन्ति अत्र स्वप्रकाश शिव एव भास्करः अत्र भास्करः स्वप्रकाशात्मा शिवः तद विमर्श विभवा मरीचयः तस्य विमर्श प्रसक्ता विमर्शात्मिका मरीचयः भवन्ति विमर्श प्रभवः मरीचयः यैः स भासयति वेद्यमण्डलम् स्वयं भासकः सूर्यः स्वप्रकाशात्मा सूर्यः तस्य विमर्श रश्मिभिः वेद्यं प्रमेय जातं भासमानं तस्य पूजनं तस्य सूर्यस्य चित् सूर्यस्य स्वप्रकाशात्म शिवस्थानीयस्य सूर्यस्य पूजनम् अहंतया मतिः तस्मिन् योऽसौ आदित्ये पुरुषः
यश्च सोऽहमस्मि इत्यादि अहंग्रहोपासनया तस्य पूजनं भवति। अतएव तत्र ये विदुषाम् अध्यात्म तत्र रहस्य पारंपरिकानां पूजनम् ईदृशं भवति। ईदृशाय सूर्याय ईदृशम् अर्घ्यं दीयते। लौकिकानां तु उदीयमाने सूर्ये अंजुलादिभिः अंजुलादिपरिमितेन जलेन अर्घ्यं प्रदीयते। यैः सभासयति वैद्यमण्डलम् तस्य पूजनमहन्तया मतिः। अथ इदानीं पंचप्रेतेषु अन्यतमं शिवम् आश्लिष्य कमलासनस्थितां शक्तिभट्टारक भट्ट हासनिरतां वर्णयत्। स्थितिविशेषमासक्तां कालीं स्तुतिप्रवणतया अभिमुखयति। सत्सुताब्धिरसभृतकलान्तरी सत्सुधाभिरसभृत्कलान्तरी गर्भषोडशकलाब्जविष्टरम् गर्भषोडशकलाब्जविष्टरम् प्रेतमुज्झितगमागमं शिवे। प्रेतमुज्झितगमागमं शिवे स्मेरभूः सरसिजं त्वमाश्रिता। स्मेरभूसरसिजं त्वमाश्रिता। हे शिवे त्वं सरसिजम् आश्रिताः। स्मेरभूः धरस्मेर उत्तमनायिकायाः हास्ये अत्र मन्ये इहापि सौम्यरूपम् एव मातुः प्रस्तौति महाकविः। रौद्र रूपे तो आर्भटी भवति। आर्भट्यां प्रकटविकटदंष्ट्रा तत्र किं भवति? आर्भटी। आर्भट्या शशिखण्डमण्डितजटाद्यूतन्मुण्डसृजां तादृशं भवति आर्भटी। आर्भट्टी रूपं भवति रौद्ररूपाय असुरादि यद्वा विमर्शप्रतीपान् दमयितुं भगवत्याः यद्रौद्रं रूपं तत् भवति आर्भट्या। किन्तु अत्र दरस्मेरः स्मेरभू सरसिजं त्वमाश्रिता। त्वं सरसिजम् आश्रिताः। सरसिजस्य षोडशकलाब्जविष्टरं तत्र षोडशकलाः आद्यायाः क्रमेपि यथा अस्मदादीनां षोडशकलाः भवन्ति। वैदिके वेदेषु उपनिषत्सु षोडशकलाः भवन्ति। पूर्णा प्रीता प्रपा इत्यादि षोडशकलानां षोडशतिथीनां नामधेयानि भवन्ति। एवं एतेषाम् एतान्नेव आदाय परमेश्वरः ये वैदिकासु उपासनासु अनधिकृताः सन्तः तेषाम् अनुग्रहाय तत्र अकारादि क्षकारान्त आकारादि अहकारान्त पर्यन्तानां षोडशकलानां षोडशनित्यानां रूपेण येषाम् उपासनायाः क्रमं प्रवर्तयामास। तो यथा आद्य श्रीक्रमे कामेश्वरी भगमालिनी नित्यक्रीणा भैरुणावनिवासिन्यादयः षोडशनित्याः भवन्ति। एवं आद्यायाः क्रमेपि षोडशनित्याः भवन्ति। तो येषां षोडशनित्यायाः कलानां षोडश कलात्मके अब्जे अब्जस्य अभ्यन्तरे विष्टरम् आसनं यस्याः सा भवति षोडशकलाब्जविष्टरम्। षोडशकलाब्जविष्टरं मन्ये अत्र विशुद्धिचक्र इत्यस्य अपेक्षया प्रोक्तं। विशुद्धिचक्रे षोडशकला भवन्ति न वा? षोडशदलानि भवन्ति। एकैकस्मिन् दले एकैका कला भवति। एवं तत्सुधाब्धिरससंभृतकलान्तरी कलायाः अन्तरे तस्य सुधाब्धिरसेन संभृतं या कलान्तरी या अर्थात षोडशी सादाख्या सप्तदशी कला षोडशकलाब्जविष्टरस्यभ्यन्तरे मध्ये स्थिताः प्रेतमुच्चितगमागमं शिवे। द्विप्रकारा प्रेता प्राक्तने श्लोके आगताः। एकं पंचमहाभूतात्मकं द्वितीयं कार्यकरणात्मकं प्रेतं। त्रयोदश कार्यकरणात्मकं प्रेतं पुरा द्विप्रकारम् आगतः। अतैव प्रेतं तत्र उभयोः तत्र ऐक्यमपेक्षया एक एव प्रेतः। प्रेतम् उज्झित गमागमं शिवे। तत्र मुख्यत्वात् आकाशतत्त्वस्य एतान् किं प्रेताविधानागतान् एतान् चक्रबहिस्थितान् सुरगणान् वन्दामहे सादरं। पृथिव्यप्तेजु वायुवाकाशादीनां
पंचप्रेत इति संज्ञा भवति। पंचप्रेतस्य उपरि महाकामेश्वरस्य अंके भगवत्याः आसनं भवति, तत्र भगवती विराजमाना। किन्तु आकाशतत्त्वस्य चतुर्षु व्याप्त्या एक एव प्रेतः स च आकाशतत्त्वाधिपतिः आकाशाधिपतिः सदाशिव इति प्रेताभिधानागतान्। पृथ्वीं व्याप्नोति, जलं व्याप्नोति, अग्निं व्याप्नोति, वायुं व्याप्नोति, स्वतश्च आकाशः सर्वव्यापकत्वेन स्थितः, अतैव प्रेतम् इति एकवचनम्। गमागमं शिवे प्रोज्झित गमागमं शिवे। तो तत्र आरोह अवरोह यथा कलांतरी कलांतरे स्थितः कलांतर षोडश कला व्यतिरिक्ता सप्तदशी साधाख्या कला रूपेण विराजमाना। तां कलामाश्रित्य सा कला नोदेति नास्तमायात्। प्रतिपद मुख्यराकांत स्थिति मंडलेषु या कलाः संकोच विकासं प्राप्नोति तेभ्यः विलक्षणा तर्हि साधाख्या कला इति उच्यते। तो कलांतरी प्रोज्झितगमागमः प्रेतम् उज्झितगमागमं शिवे प्रेतुज्झितगमागमं प्रेतं सरसिजं प्रेतं सरसिजं समाश्रित्य तस्योपरि प्रेतं समाश्रित्य स्मेरभूः अतीव सौम्य सदा परमेश्वराकारे ध्यानस्थिमितलोचनाः नृत्याकारका भगवती षोडशदल कब्जे षोडशदल पदमे तस्याभ्यन्तरे सप्तदशीं सादाख्य कला रूपेण स्थिताः और कीदृशी स्मेरभूः। तत्र दरस्मेरः उत्तमनायिकायाः दरहासः स्मेरहासः भवति। तस्मिन् अट्टहास अटाट्टहास इत्यादि आरभटीं परित्यज्य भगवती कीदृशी वर्तते यत् स्मेरः ईषत् स्फुटितदंष्टापि न भवति। अनावृत रदनाः स्मेर स्मेर तस्य नाम स्मेर भवति। ये ओष्ठयो नाट्यशास्त्रे स्मेरः भवति दरस्मेरः ईषत् स्मेरः भवति यत्र दशनानां दर्शनं न भवति केवलम् ओष्ठयोः अधरोष्ठयोः इव ईषत् चालनं भवति। तच्च अतीव सूक्ष्मं दरस्मेर किञ्चित् स्मेर तत्र अति उत्तम नायिका विषयम् एतत्। तो एवं विधं भगवत्याः सादाख्य कलारूपम् अष्ट तत्र किं नाम अष्टदल कमल विशुद्धि चक्रान्तर्वर्ती आकाशात्मकं प्रेतस्य उपरि स्थिताः तत्र गमागमः न भवति। प्रवेश निर्गमाकुलः तत्र प्रतिपत्कलामारभ्य पूर्णिमापर्यन्तं पूर्णिमामारभ्य पुनः प्रतिपत्पर्यन्तं यत् कलानां प्रवेशः भवति सूर्ये चित् सूर्यस्य उपरितने चित् सूर्यस्य वृत्तान्तम् आगतं भातनुः। तो भातनुः किं भवति भातनुर्भवति भातनुः सूर्यः ब्रह्माण्डान्तर गृहपतिरिव स्वात्मयागं करोषि आमावास्यां विघसमिवखे तत्कला शेषमश्नन् ब्रह्माण्डान्तर गृहपतिरिव स्वात्मयागं करोषि। देवं भगवान् सूर्यः चित् सूर्यः शिवस्थानीयः प्रतिपद अमावास्यायाम् एका कला स्वस्मिन् आरोपयति। अन्या सर्वा कलाः प्रविलीयन्ते एका कला भगवती सूर्ये चित् सूर्ये निवसति। पुनः किं नाम पुनः आपूर्यमाण पक्षे संप्राप्ते तस्मात् कलातः अन्याः कलाः निर्गच्छन्ति पुनः च तस्मिन् अतएव साम्बेन प्रोक्तं तत्कलाशेषमश्नन्। सूर्यः भगवान् सूर्यः विघसमिवखे तत्कलाशेषमश्नन्। खे आकाशे विघस रूपेण स्थिता एका यज्ञशिष्याशिनः सन्तः मुच्यते सर्वकिल्बिषात्। तत्र विघस इति नामधेयं चरुः शेषम् अश्नन् स्वस्मिन् प्रविलाप्य ब्रह्माण्डान्तर गृहपतिरिव स्वात्मयागं प्रकुर्षे। तदनन्तरं प्रतिपद आरभ्य पूर्णिमा पर्यन्तं कलाः चित् सूर्यात् निर्गच्छन्ति पुनश्च तस्मिन्नेव प्रविलीयन्ते। एका कला तस्मिन् अर्थात् सादाख्या सप्तदशी कला भगवती सूर्यनारायणे सूर्ये चित् सूर्ये
स्वप्रकाशात्मनि चित्सूर्ये निवसति। तो तस्याः कलायाः स्मेरभू सरसिजं प्रेतमुज्झितगमागमं तस्याः गमागमः न भवति। सा कला न तु उदयति न तु अस्तमायाति, अतएव सादाख्या सदैव तिष्ठति इति सादाख्या कला। स्मेरभूः स्मेरधरस्मेर मुखवती सरसिजं त्वमाश्रिता। अदेव सौम्य रूपम् आसाद्य त्वं षोडशी कलारूपेण महाषोडशी रूपेण भगवती सरसिजं चित् विशुद्धिचक्रस्य द्वादश षोडश कलात्मकं सरसिजं आकाशं सरसिजं कमलम् आश्रित्य तत्र भवती भवत्याः स्थानं वर्तते। हे शिवे शिवस्य अर्धांगिनी सती नित्यसिद्धा या सुधा न तु समुद्रमन्थरम् उद्रताः अस्या अस्थायित्वात्। नित्य अवधिः समुद्रस्तं बिभर्तीति बिभर्तीति कर्तरि क्विट्। यथास्थितं रूपम् आन्तरिकला न तु बाह्या। आन्तर्या नित्यसिद्धत्वात् ये आन्तरिकला भवति अन्यतमा। सदाशिवे स्वकलान्ते लीयते सचराचरं। सदाशिवस्य सप्तदशी या कला वर्तते तस्याः नित्यसिद्धत्वं वर्तते। यद्यपि पंचकृत्यकारिण्याः तस्याः शुचिसंहारो तु त्वरावु अन्तावैव, तथापि स्वरूपस्थितेः स्थायित्वस्याभियुक्तेः नित्यत्वेन आमननात् तथा निर्देशः। सरसिजमार्शिता कमलासनस्था त्वं गर्भे यन्तः स्वरूपे यः षोडशकलः पुरुषः। ये षोडशकलाः पुरुषः शिवः पुरुषे षोडशकले तामाहुः अमृतां कलाम्। षोडशकलः पुरुषः और तस्य अभ्यन्तरे अमृता कला भवति। षोडशकलः पुरुषः कीदृशः? षोडशकला पूर्णपुरुषः। अत्र षोडशकलाः अस्य वृदारण्यके यद्यपि वृदारण्यके षोडशकलाः प्राणः मनः बुद्धि पंचमहाभूतानि इंद्रियाणि इत्यादि रूपेण षोडशकलानां निर्देशः कृतम्, तथापि अस्माकं परंपरा रहस्यागम परंपरायां अपः पृथिव्याः पंचकला अपां चत्वारः त्रीणि वह्नेः आपः कलाद्वयम् और आकाशस्य एक कला इति आहत्य पंचदशसु कलासु व्याप्ता षोडशी कला एवं षोडशकलायाः तत्र व्याख्यानं भवति। कथं भूतोऽसौ अब्जः विष्टरः प्रच्छदपटैवासनं तस्य यस्य तम् उज्झितगमागमौ प्रेतं सदाशिव ब्रह्म विष्णुरुद्रा पंचप्रेता तेषु अन्यतमम्। आश्लिष्टा विपरीत क्रिया स्थिता स्मेरा भवति विग्रहे कर्तरि क्विप प्रयोगः। स्मेर भू कृभुवस्तयः क्रिया सामान्यवचनाः यदि नियमात् भूरत्र करणार्थः। स्मेर कर्तरि अट्टहासकारिणी सती विराजसे विजृंभसे वा इत्यर्थः। तो स्मेर कर्तरि स्मेरः गमागमवर्ज्यम् अत्र अट्टाट्टहासकारिणीं सतीं विराजते तत्र अतीव सौम्य रूपत्वात् मतान्तरे अत्र अट्टाट्टहासः इति पदं विसंगतं। यतो हि भगवत्याः स्मेरभूः अतीव सौम्यम् और अत्र आश्लिष्य विपरीत क्रिया स्थिता तत्र गमागम इति उक्ते षोडश पंचदश कलानां गमागमः भवति। तेभ्यः विलक्षणा षोडश कलानाम् अपि गमागमः भवति। षोडशीम् अतिरात्रं गृह्णाति षोडशीतिरात्रं न गृह्णाति। षोडशी कला पंचदशसु व्याप्ता मन्यते। तेभ्यः व्याप्य व्यापक भावात् विनिर्गता व्याप्य व्यापक भाव अतीताः भवति सप्तदशी कला। गमागम वर्जनम् उभयोः कमलासन स्थितिः तत्र काल्याः शिवेन सह तादृक हार्दसुरतायाः तन्त्रान्तरेषु सविशेषं वर्णितत्वात्। तन्त्रात्मेषु तत्र विपरीतरतासक्ता इत्यनेन पुरुषस्य उपरिवर्तित्वा
तत्र प्रधान पुरुष प्रकृति पुरुषयोः सामरस्य विपेक्षया प्रधान पुरुषस्य उपरि हि प्रकृतेः प्रधानत्वव्यपेक्षया प्रोक्तम् उपरितना भगवती पुरुषस्य वक्षसि क्रीडसि। यदा ये वैष्णवेषु तु वर्तते तत्र रतिशास्त्रे वर्तते राजसि उरसि मुरारे, तत्र मुरारी स्थानीयः परमेश्वरः और श्री राधा स्थानीया भगवती अस्य उरसि विराजमाना। तत्र प्रकृतेरैव सर्वत्र प्राधान्यं वर्तते। प्रकृतिमन्तरेण पुरुषस्य स्वपरावभासकत्वाभावात् विमर्शशक्त्याः एव विलसितेन शिवः शिववत् प्रतीयते, शिवव्यतिरिक्तः शिवव्यतिरिक्तवत् प्रतीयते। अतएव ये एकान्ततः शाक्ताः सन्ति तेषां दृष्ट्या प्रकृतेरेव तावत् प्राधान्यं वर्तते। अथ इदानीं चंद्र शरीर शक्ति शरीरयोः साम्य वैषम्य वर्णन पूर्वकं चंद्रगत आह्लादकत्वं शाक्ताह्लादकत्वं स तुलां कथमप्यर्हति इति तथ्यं पद्येन स्तुन्वन् शक्ति वैभवं स्मरन् स्वात्मानं कृतार्थयन् परान् प्रेरयति। इदानीं चंद्रशरीरः शक्तिशरीरः हकारठकारः तत् सर्वं भवति केवलं शिष्याणां बुद्ध्यादौ अवताराय अनुष्ठान सौकर्याय एवं सूर्य चंद्र इत्यादीनां निरूपणं क्रियते, इत्यादीनां संकेतमात्रं वर्तते। वस्तुतस्तु तत्र लिखितं मानसपूजास्तोत्रे किं वर्तते, ये चूर्णीकृतं द्रागिव पद्मजेन तुदानन स्पर्धि सुधांशुबिम्बम्। इदानीं विकासी पुष्पस्य पुष्पाञ्जलिः देव्यै समर्प्यते, तदानीं भगवता भाष्यकारेण उक्तं ये विकासी जाति कुसुमोत्करं कथं प्रतीयते मन्ये अमर्ष असहिष्णुना त्वदाननस्पर्धी त्वदाननेन स्पर्धमानः सुधांशुबिम्बः अर्थात् चन्द्रमसः बिम्बं चूर्णीकृतं पुष्टिका प्रहारेण ईदृशं चन्द्रमसः कला तव तुलनायां किमपि नास्ति इति ज्ञापयन् आत्मनः कृतार्थतां परान् प्रेरयति। निष्कलङ्कमनवेक्षितक्षयम् यामिनी दिवसतूलजृम्भणम् स्वप्रकाश विनिमग्न चिज्जडम् चंद्रवर्ष्म यदि चंडिके समम्। अत्र चंडिका इति सूर्यस्य चंद्रमसः तुलना क्रियते कस्यचित् सुंदर्याः नायिकायाः मुखलावण्यादिकं निरूपयितुम् अहो चंद्रमुखी चंद्रवदनी विधुवदनी इत्यादि पदेभ्यः। तो अत्र कविः चंद्रमसः तव तुलनामपि आरोढुं नास्ति सामर्थ्यम् इति ज्ञापयितुं तत्र तुलनात्मकम् उभयोः विवेचनं करोति। निष्कलङ्कम् अनवेक्षितक्षयं तव मुखं तु निष्कलङ्कम्, तव मुखं निष्कलङ्कम् और अनवेक्षितक्षयं चंद्रमसः चंद्रमा क्षीयते पुनः उदयति तादृशं तव मुखं नास्ति। यामिने दिवसतूलजृम्भणं, तो यामिनी दिवस दिवाकाले किंचित् तस्य क्षयः भवति, तत्र केवलं किं तस्य लावण्यं व्येति और केवलं सूर्यरश्मीन् आदाय रात्रौ चकासमानः भगवत्याः मुखारविन्दं मुखबिम्बं तादृशं नास्ति। स्वप्रकाश विनिमग्न चिज्जडम्, तो तद विपरीतेन भगवत्याः मुखारविन्दं कीदृशं स्वप्रकाशः। तत्र भगवत्याः मुखस्य प्रकाशकत्वेन
कस्यचित् प्रकाशनेन कस्य प्रकाशनाय कश्चित् अन्यः दीप इत्यादीनाम् आवश्यकता न भवति स्वप्रकाशात्मकत्वात्। किं पुनः श्रीमद्वाग्भवकूटैक स्वरूपमुखपङ्कज भगवत्याः पञ्चारणस्य वाग्भवकूटस्य मुखात्मकं भवति भगवत्याः रूपम् और तस्मिन् स्वप्रकाशात्मनः तत्र वह्नि इत्यादीनां वह्नि सूर्य चंद्रमा इत्यादीनाम् अपि प्रकाशकत्वात् स्वप्रकाशः विनिमग्नचित् जडं तस्मिन् सम्पूर्णं जडा जड प्रपञ्च तस्मिन् सम्पूर्णं चेतना चेतन प्रपञ्च जातं भगवत्याः मुखारविन्दे समाविष्टम्। चंद्रवर्ष्म यदि चंडिके समम, तो तव मुखम कीदृशं हे चंद्रवर्ष्म चंद्रमसः कलेवरम हे चंडिके हे भगवती। अत्र यद्यपि तत्र चंडिके इति चडी क्रोध तत्र चंडिके इति चडी कोपे इति धातोः चंडिका भगवत्याः मुखारविन्दस्य सूर्या चंद्रमसं चंद्रमा तत्र चंद्रम अपेक्षा अपि सौम्यतरं ज्ञापयितुम् एवं उपक्रमः वर्तते। तो अत्र चंडिका इति पदं किं वर्तते, चंडिका इति पदं विसङ्गतं प्रतीयते। किन्तु कविना किं प्रोक्तं, चंडिके हे चंद्रवर्षम चंद्रमा चंद्रमसः शरीरं हे चंडिके यदि त्वत्समं, तो तर्हि उभयोः तो बहु आकाशपातालयोर्भेदः वर्तते। तो एवं यामिनी दिवसतूलजम्बणं स्वप्रकाश विनिमग्नचिज्जडं तव आननं तव मुखेन चंद्रमसः तुलना कथं शक्यते न कथमपि इत्यर्थः। अत्र चंडिके इति चडिकोपे क्रोधारहाणां कोपनशी चित्ते कृपा समननिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रये भुवनत्रयेऽपि योग्याननं तव योग्याननं विलोकयतां तदेतत्। इदानीं महिषः दृष्ट्वा तु देवि कुपितं भृगुरीकरालम् उद्यत्सशाङ्गसदृशच्छवियन्न सत्यः प्राणान् मुमूच महिषस्तदतीव चित्रम्। तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन। महिषासुरः भवत्याः रौद्रं रूपं विलोक्य प्राणान् न तत्याज जीवति इति महदाश्चर्यं। तो कथमभूत्, योग्याननं तव विलोकयतां तदेतत् तव अतीव सौम्यं रूपं विलोक्य किं भवति, न ममार धिया न ममार यद्यत् शशाङ्कसदृशच्छवियन्न सत्यः प्राणान् ममोच महिषस्तदैवी च कैर्जीकृतान्तकदर्शनेन। अस्य अग्रे किं वर्तते, कैर्जीव्यते कुपितान्तकदर्शनेन कैर्जीव्यते कुपितान्तकदर्शनेन। अस्य अग्रिमः श्लोकः तत् भगवत्याः चंडिकाया चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि। उभयोः तत्र विरोधी भावः वर्तते। रौद्र भयानकयोः सौम्यवात्सल्ययोः विरोधी भावः वर्तते। तो उभयोः युगपत् एकस्मिन्नेव अधिकरणे केवलं भगवत्यामेव यथा विनिमग्नचित् जडं चैतन्यमपि जडमपि युगपत् एव भगवत्याम् आहितम्, एवमेव विरोधी भावानाम् अपि रौद्र और वात्सल्य भवति कस्य करुणरसस्य अनुभवः। वात्सल्यं कस्य अनुभवः भवति, करुणरसस्य। कारुण्यं वात्सल्यं एतेषाम् और क्रोध आरभटी वीरः रौद्र विभत्स भयानकादीनां सह एव एकस्मिन्नेव अधिकरणे अवस्थानं केवलं भगवत्या एव विग्रहे भगवत्याः एव तत्र देव्यामेव संभवति इति प्रतिपादयितुं चंडिके चंद्रवर्ष्म यदि चंडिके समं। तत्र चंडिके क्वचित् अत्र लिखितं क्रोधारहाणां कोपनशीले दयारहाणां करुणारसागरे। तो करुणारसस्य
और क्रोधस्य आर्भट्याः अपि एक एव वर्तते। एकैकशः चन्द्रसुधा सुरा सोमस्य पंचदश कलाः पिबन्ति। प्रथमां पिबते वह्नि, द्वितीयां पिबते रवि, विश्वे देवा, तृतीयां तु चतुर्थी सरिताधिपाः, पंचमीं तु वषटकारा, षष्ठीं पिबति वासवः, सप्तमी ऋषयो दिव्या, अष्टमी मजये कपात्, नवमीं कृष्णपक्षस्य मः प्राश्नाति वै कलां, दशमीं पिबते वायु, पिबत्येकादशी ममा, द्वादशी पितरः सर्वे समं प्राश्नन्ति भागशः, त्रयोदशीं धनाध्यक्षः कुबेरः पिबते कलां, चतुर्दशीं पशुपतिः, पंचदशीं प्रजापतिः। षोडशी कला पर्यन्तं षोडश कला पूर्णः भगवान् तत्र षोडशदल पद्मस्य अस्य पूर्वतरे श्लोके यत् निरूपितं तस्य मध्यवर्ती कर्णिकायां सप्तदशी कला सादाख्या कला वर्तते। तस्याः कलाया गमागमः वृद्धिह्रासौ वृद्धिह्रासः वृद्धिः ह्रासश्च न भवति। रघुवंशस्यपि उदाहृतं पर्यायपीतस्य सुरैर्हिमांशो कलाक्षय श्लाघ्यतरो हि वृद्धे। सुरैः हिमांशोः कलाक्षयः श्लाघ्यतरः, वृद्धे श्लाघ्यतरः। पर्यायपीतस्य पर्यायपीतः हिमांशोः कलायाः एभ्यः पीते सति तत्र लघुत्वम् आयाति, तदनन्तरं वृद्धि, किन्तु वृद्धेः श्लाघ्यतरः। विधिर्भूयो भूयो निबिडयति। तत् सौन्दर्यलहर्यां लिखितं यथा ये महिलादयः मेकअप इति नामधेयः कुर्वन्ति, क्रीम इति नामधेयः भवति एकस्मिन् टिब्बी इत्यस्मिन्, तो ततः आदाय प्रतिदिनं क्रीम इत्यादि उपलेपं कुर्वन्ति, तो प्रतिदिनं तत् क्षीणं भवति। सप्ताहान्ते तो डिबिया इति नामधेयः तस्मिन् विधिर्भूयो भूयः निबिडयति भूयेन महसा तस्मिन् पुनः पूर्यते। देव्याः मेकअप श्रृंगारादौ तत् प्रति किंचित किंचित प्रतिदिनम् आदाय न्यूनतामेति, और अमावास्याम् आरभ्य विधिर्भूयो भूयः तत् पूरयति। तत्र रघुवंशे कलाक्षय श्लाघ्यतरो हि वृद्धेः कलाक्षयः श्लाघ्यः भवति, यतो हि अन्येभ्यः पीयमानः। सूर्यात् प्रकाशमासाद्य चन्द्रः प्रकाशति इति उक्तम्। ये इदानीं एभ्यः सांप्रतिकैः इदानीमेव ज्ञातम्। क्यों जी? सांप्रतिकैः बॉबी भट्ट जी, ये ज्योतिष शास्त्रे वराह मिहिरेण पूर्वमेव प्रतिपादितम्। वराह मिहिराचार्यः कदाचित् अभूत्? जी सप्तमी शताब्दी वर्तते स्वामी जी। सप्तमे जी सप्तमे शताब्दे एभ्यः ज्ञातं यत् चन्द्रवर्ष्मणि सूर्यात् किं वर्तते, सूर्यात् प्रकाशमासाद्य चन्द्रः प्रकाशते इति। चन्द्रमसः स्वकीयं प्रकाशः न भवति चन्द्रमसः। पुरा एभ्यः इदानीमपि पाश्चात्यैः न ज्ञातम्। अष्टादश शताब्दौ अपि एभ्यः न ज्ञातम्। सर्वेभ्यः एवमेव ज्ञातं ये चन्द्रमा स्वप्रकाशः वर्तते, और किन्तु एभ्यः वराह मिहिर प्रभृतिभिः बहुकाल पूर्वमेव एवं ज्ञातमासीत्। तो परप्रकाश्यत्वात् चन्द्रमसः तुलना देव्याः सुप्रकाशात्मिकायाः संवित् शक्त्यात्मिकायाः देव्याः मुखात् तुलना न युज्यते इत्यत्र महाकवि कालिदासस्य अभिप्रायः। इदानीं शैवशाक्तोपासकाः श्रद्धालव एव काली शक्तिर्महात्मानं महिमानं ज्ञातुं प्रभवन्ति। नान्या इति साधनमर्मं जगति शिक्षयितुं कुलाकुलशब्दार्थ प्रख्यापयश्च मातरं स्तौति। इदानीं ये अस्मिन् यत् आदम रहस्यं गृहीतं वर्तते तत् केवलं श्रद्धालुभिः श्रद्धा मात्रम् अवलम्ब्य सम्यक् अधिगन्तुं शक्यते। उक्तं च शास्त्रेषु उक्तं शान्ता विद्वांसः श्रद्धावित्तो भुक्त्वा
आत्मन्येव आत्मानम् अनुपश्येत। शान्ता दान्तः उपरता स्थितिक्षुः विद्वांसः श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानम् अनुपश्येत। स्वात्माभेदेन अभ्युपगमे केवलं श्रद्धालवः शैव शाक्तोपासकाः शिवयोः सामरस्यमेव अन्यतमम् इति सिद्धान्तितं यैः ते शैव शाक्तोपासकाः एवं भगवत्याः कुलम् अकुलं कुलाकुलं स्वरूपं ज्ञातुं ज्ञापयितुं शक्नुवन्ति। जगति शिक्षयितुं कुलाकुल शब्दार्थ प्रख्यापयश्च मातरं स्तौति। किं नाम कुलं किं नाम अकुलं और किं कुलाकुलं। तत्र कुलः कुल इति सहस्रनामसो वर्तते। कुल नाम किम् अकुलं नाम किं कुलाकुलं किं तत्सर्वं प्रख्यापयन् भगवतीं स्तौति। ये तु कुण्डलशिखा कुलस्थिताः ये भवन्त्य कुलबिन्दुशालिनाः ते विदन्ति नुतवाम वैभवं पूर्णभानमय विश्वघस्मरम्। अस्य व्याख्यानं श्वः चलिष्यति। अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभासिने। प्रणम्यन्ते स्वामी। नारायण। प्रणम्यन्ते स्वामी चरणं प्रणम्यन्ते स्वामीपाद। नारायण भगवान्। नीरज जी यः भवता यानं समयेन प्राप्तं न वा? जी स्वामी चरणं प्राप्तं 5 निमिषात् पूर्वम् अहं तत्र प्राप्तवान्। नारायण। जी।